गोविंद नाम संकीर्तनं गोविंद गोविंद। ओम नमो भगवते वासुदेवाय इति श्रीमद्भागवत महापुराणं सप्तमस्कन्धः अथ दशमोऽध्यायः। नारद उवाच भक्तियोगस्य तत्सर्वम् अन्तरायतयार्भगः मन्यमानो हृषीकेशं स्मयमान उवाचः। प्रह्लाद उवाच मां प्रलोभयोत्पत्न्या आसक्तं कामीषु तैर्वरैः तत्सङ्गभीतो निर्विन्नो मुमुक्षुस्त्वां उपाश्रितः वृद्ध्यलक्षणजिज्ञासुः भक्तं कामेष्वचोदयत् भवान् संसारबीजेषु हृदयग्रन्थिषु प्रभो नान्यता ते अखिल गुरो घटेत करुणात्मनः यस्ताशिष आशास्ति न स भृत्यः स वैवनिक आशासानो न वैभृत्यः स्वामिन्याशिषात्मनः न स्वामी भृत्यत स्वाम्यम् इच्छन्योरातिचाशिषः अहं त्वकामस्त्वद्भक्तः त्वं च स्वाम्यनपाश्रयः नान्यतेहावयोः अर्थो राजसेवकयोरिव यदि रासीष मे कामान् वरांस्त्वं वरदर्शभ कामानां हृद्य संरोहं भवतस्तु व्रणे वरम् इन्द्रियाणि मनः प्राण आत्मा धर्मो धृतिर्मतिः ह्रीस्तेजस्मृतिः सत्यं यस्य नश्यन्ति जन्मना विमुञ्चति यदा कामान् मानवो मनसि स्थितान् तर्ह्येव पुण्डरीकाक्ष भगवत्वाय कल्पते। नमो भगवते तुभ्यं पुरुषाय महात्मने हरये अद्भुतसिंहाय ब्रह्मणे परमात्मने। नृसिंह उवाच नैकान्तिनो मे मयि जात्विहाशिष आशासते मुत्रचये भवद्विदाः अतापि मन्वन्तरं ये तदत्र दैत्येश्वराणामनुपुङ्क्ष्व भोगान् कथा मदीया जुषमानः प्रियास्त्वम् आवेश्य मामात्मनि सन्तमेकं सर्वेषु भूतेष्व अधियज्ञम् ईशं यजस्व योगेन च कर्म हिन्वन् भोगेन पुण्यं कुशलेन पापं कलेवरं कालजवेन हित्वा कीर्तिं विशुद्धां सुरलोकगीतां विताय मां येष्यसि मुक्तबन्धः ययेतत् कीर्तयेन्मह्यं त्वया गीतमिदं नरः त्वां च मां च स्मरन् काले कर्मबन्धात् प्रमुच्यते। प्रह्लाद उवाच वरं वरययेतत्ते वरदेशान् महेश्वर यदनिन्दत्पिता मे त्वाम् अविद्वांस्तेजैश्वरं विद्धामर्षाशय साक्षात् सर्वलोकगुरुं प्रभुं भ्रातृहेति मृषा दृष्टिः त्वद्भक्ते मयि चागवान् तस्मात् पिता मे पूयेत दुरन्ताद् दुस्तरादघात् पूतस्ते पाङ्गसन्दृष्टः तथा कृपणवत्सल। भगवानुवाच त्रिसप्तभिर्पिता भूतः पितृभिर्सह धेनघ यत्साधोऽस्य गृहे जातो भवान् वै कुलपावनः यत्र यत्र च मद्भक्ताः प्रशान्ता समदर्शिनः साधवः समुदाचाराः ते पूयन्त्यपि कीकटाः सर्वात्मना न हिंसन्ति भूतग्रामेषु किञ्चन उच्चावचेषु दैत्येन्द्र मद्भावेन गतस्पृहाः भवन्ति पुरुषा लोके मद्भक्तास्त्वामनुव्रताः भवान् मे खलु भक्तानां सर्वेषां प्रतिरूपदृक्
कुरु त्वं प्रेतकार्याणि पितुः पूतस्य सर्वशः मदङ्गस्पर्शनेनाङ्ग लोकान् यास्यति सुप्रजाः पित्र्यं च स्थानमातिष्ठ यतोक्तं ब्रह्मवादिभिः मय्यावेश्य मनस्तात कुरु कर्माणि मत्परः। नारद उवाच प्रह्लादोऽपि तथा चक्रे पितुर्यत्साम्परायिकं यताह भगवान् राजन् अभिषिक्तो द्विजोत्तमैः प्रसादसुमुखं दृष्ट्वा ब्रह्मा नरहरिं हरिं स्तुत्वा वाग्भिर्पवित्राभिः प्राह देवादिभिर्वृतः। ब्रह्मोवाच देवदेव अखिलाध्यक्ष भूतभावनपूर्वज दिष्ट्या ते निहतः पापो लोकसन्तापनोऽसुरः योऽसौ लब्धवरो मत्तो न वध्यो मम सृष्टिभिः तपो योः बलोन्नद्धः समस्तनिगमानहन् दिष्ट्यास्य तनयः साधुः महाभागवतोर्बकः त्वया विमोचितो मृत्योः दिष्ट्या त्वां समितोऽधुना एतद्वपुस्ते भगवन् ध्यायतः प्रयतात्मनः सर्वतो गोप्तृसन्त्रासान् मृत्योरपि जिघांसतः। नृसिंह उवाच मैवं वरोऽसुराणां ते प्रदेयः पद्मसम्भव वरः क्रूरनिसर्गाणाम् अहीनाममृतं यताम्। नारद उवाच इत्युक्त्वा भगवान् राजन् तत्रैवान्तर्दधे हरिः अदृश्य सर्वभूतानां पूजितः परमेष्टिनां ततः सम्पूज्य शिरसा ववन्दे परमेष्टिनं भवं प्रजापतिं देवान् प्रह्लादो भगवत्कलाः ततः काव्यादिभिर्सार्धं मुनिभिः कमलासनः दैत्यानां दानवानां च प्रह्लादामकरोत्पत्तिं प्रतिनद्य ततो देवाः प्रयुज्य परमाशिषः स्वधामानि ययुराजन् ब्रह्माद्याः प्रतिपूजिताः एवं तौ पार्षदौ विष्णोः पुत्रत्वं प्रापितौ धितेः हृदि स्थितेन हरिणा वैरभावेन तौ हतौ पुनश्च विप्रशापेन राक्षसौ तौ बभूवतुः कुम्भकर्णदशग्रीवौ हतौ तौ रामविक्रमैः शयानौ युधिभिर्भिन्न हृदयौ रामसायकैः तच्चित्तौ जगतुर्देहं यथा प्राक्तनजन्मनि ताविहाध पुनर्जातौ शिशुपालकरुषजौ हरो वैरानुबन्धेन पश्यतस्ते समीयतुः येनः पूर्वकृतं यत्तद् राजानः कृष्णवैरिणः जहुस्त्वन्ते तदात्मानः कीटः पेशस्कृतो यथा यथा भगवतो भक्त्या परमयाभिधा नृपाश्चैध्यादयः सात्म्यं हरेस्तच्चिन्तया ययुः आख्यातं सर्वमेतत्ते यन्मां त्वं परिपृष्टवान् दमघोषसुतादीनां हरेः सात्म्यमपि द्विषां येषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतारकथा पुण्या वदो यत्रादिदैत्ययोः प्रह्लादस्यानुचरितं महाभागवतस्य च भक्तिज्ञानं विरक्तिश्च यातात्म्यं चास्य वै हरेः सर्गस्थित्यप्ययेषस्य गुणकर्मानुवर्णनं परावरेषां स्थानानां कालेन व्यत्ययो महान् धर्मो भागवतानां च
भगवान् येन गम्यते आख्यानेऽस्मिन् समाम्नातम् आध्यात्मिकमशेषतः य एतत् पुण्यमाख्यानं विष्णोर्वीर्योपबृंहितं कीर्तयेत् श्रद्धया श्रुत्वा कर्मपाशैर्विमुच्यते एतद्ध्यादिपुरुषस्य मृगेन्द्रलीलां दैत्येन्द्रयूतभवतं प्रयतः पठेत दैत्यात्मजस्य च सतां प्रवरस्य पुण्यं श्रुत्वानुभावम् अकुतो भयमेति लोकम् यूयं नृलोके भत भूरिभागा लोकं पुनाना मुनयोऽभियन्ति येषां गृहाणावसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं स वायं ब्रह्म महद्विमृत्य कैवल्यनिर्वाण सुखानुभूतिः प्रियः सुहृद्वः खलु मातुलेय आत्मार्हनीयो विधिकृद्गुरुश्च न यस्य साक्षात् भवपद्मजादिभिः रूपं धिया वस्तुतयोपवर्णितं मौनेन भक्त्योपशमेन पूजितः प्रसीदतां येष स सात्वतां पतिः स एष भगवान् राजन् व्यतनोद्विहतं यशः पुरा रुद्रस्य देवस्य मयेनानन्तमायिना राजोवाच कस्मिन् कर्मणि देवस्य मयोऽहं जगदीशितुः यथा चोपचिता कीर्तिः कृष्णेनान्येन कथ्यतां नारद उवाच निर्जितासुरा देवैः युध्यनेनोपबृंहितैः मायिनां परमाचार्यं मयं शरणमाययुः स निर्माय पुरस्तिस्रो हैमीरौज्ञायसीर्विभुः दुर्लक्ष्यापाय संयोगा दुर्वितर्क्य परिच्छदाः ताभिस्ते सुरसेनान्यो लोकान् स्त्रीन् सेश्वरान् नृप स्मरन्तो नाशयान् चक्रुः पूर्ववैरम् अलक्षिताः ततस्ते सेश्वरा लोका उपासाद्येश्वरं विभो त्राहि नस्तावकान्धेव विनष्टान् त्रिपुरालयैः अतानुगृह्य भगवान् मा वैष्टेति सुरान् विभुः शरं धनुषि सन्धाय पुरेष्वस्त्रं व्यमुञ्चत ततोऽग्निवर्णाय शव उत्पेतु सूर्यमण्डलात् यथा मयूखसन्दोह नादृश्यन्त पुरो यतः तैः स्पृष्टा व्यसवः सर्वे निपेतु स्म पुरौकसः तानानीय महायोगी मयः कूपरसे क्षिपत् सिद्धामृतरसस्पृष्टा वज्रसारा महोजसः उत्तस्तुर्मेघतलना वैद्युता इव वह्नयः विलोक्य भग्नसङ्कल्पं विमनस्तं वृषध्वजं तदायं भगवान् विष्णुः तत्रोपायम् अकल्पयत् वत्सासीत् तदा ब्रह्मा स्वयं विष्णुरयं हि गौही प्रविश्य त्रिपुरं काले रसकूपामृतं पपौ ते सुराह्यपि पश्यन्तो नन्यषेधन्विमोहिताः तद्विज्ञाय महायोगी रसपालानिदं जघौ स्वयं विशोकशोकार्तान् स्मरन् दैवगतिं च तां देवोऽसुरो नरोऽन्यो वा नेश्वरोऽस्तिह कश्चन आत्मनोऽन्यस्य वादिष्टं दैवेनापोहितुं त्वयोः अतासौ शक्तिभिर्स्वाभिः शम्भोः प्राधानिकं यदात् धर्मज्ञानविरक्तिरिद्धि
तपो विद्याक्रियादिभिः रतं सूतं ध्वजं वाहान् धनुर्वर्मशराधियते सन्नद्धो रथमास्ताय शरं धनुरुपादधे शरं धनुषि सन्धाय मुहूर्ते बीजितीश्वरः ददागतेन दुर्भेद्या हरोत्तत्रिपुरो नृप दिवि दुन्दुभयो नेदुः विमानशतसङ्कुलाः देवर्षि पितृसिद्धेशा जयेति कुसुमोत्करैः अवाकिरञ्जगुर्हृष्टा ननृतुश्चाप्सरो गणाः एवं दग्ध्वा पुरस्तिस्रो भगवान् पुरगा नृप ब्रह्मादिभिः स्तूयमानः स्वधाम प्रत्यपद्यत एवं विदान्यस्य हरे स्वमायया विडम्बमानस्य नृलोकमात्मनः वीर्याणि गीतान्यऋषिभिर्जगद्गुरोः लोकान् पुनानान्यपरं वदामि किम् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे त्रिपुरविजयो नाम दशमोऽध्यायः। ॐ नमो भगवते वासुदेवाय।